चित्सभानायकम् वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाभकुचाश्लिष्टकळेबरम् विराट्हृदयपद्मस्य त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु शिवकामी कुचाम्भोज सव्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु करस्थडमरुद्ध्वानपरिष्कृतरवादमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु नारदब्रह्म गोविन्द वीणातालमृदङ्गकैः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु जैमिनीं व्याघ्रपाच्छेष स्तुतिस्मेरमुखम्बुजः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु तिल्वविप्रैस्त्रयीमार्गपूजिताङ्घ्रिसरोरुहः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु मन्त्रनूपुरपद्मझणझणिरदिङ्मुखः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु अष्टलक्ष्मीप्रदातारम् शिष्टपालनतत्परम् इष्टार्थदायिनम् वन्दे ह्यष्टमूर्तिस्वरूपिणम् ओ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः यस्मात् सर्वम् समुत्पन्नम् चराचरमिदम् जगति इदम् नमो नटेशाय तस्मै कारुण्यमूर्तये ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तश्रुतम् महादे परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तश्रुतम् महादेव सर्वम् नाम सहस्रकम् नटेशस्य तु नामानि न श्रुतानि मया प्रभो असकृत्प्रार्थितोऽपि तन्न तत्कथितवानसि इदानीम् कृपया शम्भो वदवाञ्छाभिपूर्तये श्रीशिवः साधु साधु महादेवी पृष्ठम् सर्वजगद्धितम् पुरानारायण श्रीमान् लोकरक्षापरायणः क्षीराब्धौ सुचिरम् कालम् साम्बमूर्तिधरम् शिवम् मामेकाग्रेण चित्तेन ध्यायन्यवसदच्युतः तपसा तस्य सन्तुष्टः प्रसन्नोऽहम् कृपावशात् ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या माम् पर्यपूजयति तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरम् वरजहे वत्स यदिष्टम् मनसि स्थितम् तत्ते दास्यामि न चिरादित्युक्तः कमलेक्षणः प्राह माम् परया भक्त्या वरम् दास्यसि चेत्प्रभो रक्षार्थम् सर्वजगतामसुराणाम् क्षजाय च सार्वात्मयोगसिद्ध्यर्थम् मन्त्रमेकम् ममादिश इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके सञ्चिन्त्यानुत्तमम् स्तोत्रम् सर्वेषाम् सर्वसिद्धितम् नटेश नाम साहस्रमुक्तवानस्मि विष्णवे तेन जित्वा सुरान् सर्वान् रक्ष सकलम् जगति सार्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके
पठनान्मननाद्यस्य नृत्यम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणु हे देवी नाम साहस्रमुत्तमम् ओम् अस्य श्रीनटेशसाहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता ॐ श्रीशिवाय नमः इति बीजम् ॐ अनन्तशक्तये नमः इति शक्तिः ॐ श्रीमहेश्वराय नमः इति कीलकम् श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा ॐ वषट्काराय नमः मध्यमाभ्याम् वषटे ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम् ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषटे ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फटे ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखारी वषटे ॐ हुङ्काराय नमः कवचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषटे ॐ फट्कराय नमः अस्त्राय फटे ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानम् ध्यायेत्कोटिरविप्रभम् प्रणयनम् शीतांशुगङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निम् डोलकराभजम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हाराम् जपस्रक्षुकाम् कटिकराम् देवीम् सभेशम् भजे ऊर्ण्याससुडोलवह्निसुखभृद्वामम् कराम्भोरुहम् ढक्काच्छाक्षस्रकुत्वलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसत् दक्षाङ्घ्रिमर्धाम्बिकम् सामीवस्त्रसुवेणिदृक्कुचभरम् ध्यायेन्नटम् मेलनम् ध्यायेदात्मविमोहसंस्थितपदम् रक्तांशुकम् शङ्करम् किञ्चित् कुञ्चितवामपादमतुलम् व्यालम् बबाहुम् त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभजम् पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम् लम् पृथिव्यात्मने गन्धम् कल्पयामि हम्माकाशात्मने पुष्पम् कल्पयामि यम् वायुवात्मने धूपम् कल्पयामि रम्वह्नात्मने दीपम् कल्पयामि वम् अमृतात्मने अमृतम् कल्पयामि संसर्वात्मने सर्वोपचाराणि कल्पयामि ॐ श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवागमः अखण्डानन्दचिद्रोपः परमानन्दताण्डवः अपस्मृजन्यस्तपादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानः कृष्णपिङ्गलः करिचर्माम्बरधरः कपाली कलुषापहः कपालमालाभरणः कङ्कालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुकन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराब्जधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमरुनिध्याननिर्जिताम्बोधिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डकाण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यप्रमाणज्ञो भ्रमरायितनाट्यकृते वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विराण्मयः
विराड्हृदयपद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्यजाकृतिः व्याघ्रपादप्रियो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्यसाक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रारसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृते वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदजो निर्वेदाङ्गो वेदसंस्तुतः वैकुण्ठवल्लभो वर्ष्यो वैश्वानरविलोचनः समस्तभुवनं व्यापी समृद्धिः सततोदितः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलत्ववर्जितः जह्नुकन्याधरो जन्मजरा मृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः शुचिस्मितः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपः सुराध्यक्षः शुभ्रोः सुखगणः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भद्रवत्सलः भगनेत्तहरो भर्गो